परमजी शक्तितः 2025 मई मासः सफलः अभवत्। अत एव मासिक परम निवेदनः पप्रवा 1तः 8 पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। पप्रवा 9। परम जी, अस्मिन् परम निवेदने स्वस्य दिव्य शक्तिं देहि। मई मासे मम कृते च P3Y कृते लाभप्रदं कृत्वा अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। मया स्वदेशः समृद्धः कर्तव्यः। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत्कुरु। धनस्य समुचितरूपेण उपयोगः करणीयः। अहं P3Y प्रचारार्थपि व्यययिष्यामि। ऋणमुक्तिं ददातु। धनेन प्रगति तथा व्यापारे प्रगति कृत्वा अपि अहं परमजी सम्मुखे तथा च डॉक्टर अजित सम्मुखे विनयशीलः भविष्यामि। P3Y कृते समयं गृह्णामि। चार्टर्ड अकाउंटेंट इत्यादयः मम पक्षे एव तिष्ठन्ति। गुरुवासरे आयवृद्धि P3Y कक्षायां भागं गृह्णात्। अहं जनान् वक्ष्यामि। P3Y शक्तिः आयवृद्धिवर्गे स्थगितं कार्य पारं कृत्वा उपयुज्यते यत् लाभप्रदम् अस्ति। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि सिद्धानि भवन्तु। मम लम्बितं कार्यं शीघ्रं सम्पन्नं कुर्वन्तु। अस्मिन् मासे अहं यत् पप्रकरोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु। यशः ददातु। अहम् अतीव उत्तमः P3Y प्रचारकः भवितुम् इच्छामि तथा च परमजी इत्यस्य प्राणिनः अन्वेष्टुम् इच्छामि। मम मासः उत्तम पारित। अस्य कृते अहं मम क्षेत्रे 500 परिवारेषु गुड्लक पप्रकार्ड प्रदास्यामि। अहं P3Y प्रेरक गुरु भविष्यामि। अहं प्रति बुधवासरे मासस्य अंतिम बुधवासरे च मम प्रचारकार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वदामि। P3Y इत्यस्य शक्तिना अधिकानि सस्यानि भविष्यन्ति। पशूनां दुग्धस्य वर्धते, गुणवत्ता वर्धते, महत्तलाभः भविष्यति। साहसं ददातु। अज्ञातजनानां कृते P3Y इत्यस्य प्रचारार्थ साहसं ददातु। P3Y इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः P3Y कर्ता अस्मि। अन्येषाम् अपि करिष्यामि। मई मासे अस्मिन् ग्रीष्मऋतौ शरीरं मनः च अधिकं स्वस्थं वर्तते। रोगप्रतिरोधकशक्तिः वर्धते। अतिसार, मलेरिया, ताप आदि रोगाः न भवेयुः। तापं न बाधते। यदि रोगः आगच्छति तर्हि पप्रजलात् दूरं भवति। मासस्य अन्तिमे रविवासरे रोगनिवारण P3Y कक्षायां भागं गृह्णात्। मनः च मम कृते P3Y कृते सुखी कुरु। अहं प्रतिदिनं परमयोगं करिष्यामि। त्रिवारं नित्यपरमयोगं, त्रिवारं वा अधिकवारं विशेषपरमयोगं च करिष्यामि। सद्बुद्धिः वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् निष्कासयन्तु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय P3Y सार्वजनिककार्य अपि कर्तव्यम्। अहं शुक्रवासरे इंटरनेशनल क्लब मीटिंग, परमजी वचन वाचन एवं परमजी ध्यान कक्षायां भागं गृह्णामि। अहं जनान् वक्ष्यामि। शुक्रवासरस्य वर्गे रोगनिवारणशक्तिस्य उपयोगः भविष्यति, येन रोगे राहतं प्रदास्यति। मई मासे P3Y इत्यस्य तार्किकप्रचारस्य विशेषबुद्धिः शक्तिं च ददातु। अहं दैनिक साप्ताहिकम् ऑनलाइन P3Y कक्षा, P3Y THF अथवा अन्य शाखा चैनलेषु भागं गृह्णामि। अहं देशे विश्वे च विपत्तिग्रस्तानां जनानां कृते गुड्लक पप्रकार्ड प्रदास्यामि।
पप्र परमयोगं च पाठयिष्यामि। तेषां नाम, मोबाइल नंबर, क्षेत्रम् आदि P3YPs इत्यस्य गूगल फॉर्म रूपे प्रविशन्ति। द्विव्यक्तिस्य P3Y प्रेरकगुरु भविष्यति। अहं जनानां कृते P3Y इत्यस्य त्रीणि महान् सूत्राणि कथयामि। एकं सत्यं, P3Y शक्तिना सह कार्य कर्तव्यं। जगति कोऽपि विधिः नास्ति यस्मिन् P3Y शक्तिः कार्य न करोति। द्वौ, पात्रता, प्रामाणिकता, आज्ञापालन, वीरता। हसन भव मां हसन भव। P3Y कक्षासु उपस्थिताः भवन्तु। उमरगामं गच्छन्तु। त्रय, जयघोष। उपदेशं विना मोक्षः नास्ति। मम कुले शान्तिः सुखं च भवतु। मया अनावश्यक क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति, उत्तमाः भवन्ति, तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु। उत्तमं सङ्गतिप्रदत्वम्। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। मम सद्बुद्धिः ददातु। बालकानां कृते P3Y इत्यस्य 16 संस्कार ददातु। सत्यं शिक्षयतु। अहं प्रतिदिनं बालकान् कुशलविद्यार्थी परं निवेदनं पाठयिष्यामि तथा परं विद्यामन्त्रदीक्षां प्रदास्यामि। गृहे धनवृद्धिहेतु अस्य कृते अहं परं लक्ष्मीमन्त्रदीक्षाम् अपि गृह्णामि। अहं P3Y गर्भगीता पठामि। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोषहरे। पनोति ग्रहाणां दुष्प्रभावः, शत्रुस्य दुष्टदृष्टिः, हानिकारक संगतिः, भूताः, आर्थिक समस्याः, दुर्घटना, अग्निः, भूकम्पः, तूफानः, प्राकृतिक विपत्तिः, नकारात्मक विचाराः इत्यादयः बाधाभ्यः मम परिवारस्य रक्षणं कुर्वन्तु। गंभीर स्थितिः न उत्पद्यते। यदि आगच्छति तर्हि अहं P3Y शक्तिना सह पारं करिष्यामि। अधिक P3Y शक्ति इच्छुक कट्टर P3Y कर्ता परमजी इत्यस्य आदेशानुसार उमरगाम PDME यात्रां निरन्तरं करिष्यति। उमरगाम PDME यात्रा कक्षायां भागं गृहीत्वा पितृदोष निवारण भवति। परमजी इत्यनेन उमरगाम तीर्थस्थलं PDME स्थलं कुम्भस्थलं कृतम् अस्ति। एतत् यात्रां कृत्वा मनः अद्भुत शान्तिम् इच्छां च P3Y कुम्भशक्ति इत्यस्य लाभं च प्राप्नोति। कस्यापि यात्रायाः यात्रां कृत्वा सा यात्रा उमरगाम PDME यात्रां कृत्वा अधिकं फलप्रदं भविष्यति। उमरगाम PDME यात्रा पितृशान्तिं कक्षा 2025 मई 11 रविवासरः प्रातः 9 वादने उमरगाम समुद्रतटे भविष्यति। कक्षायाम् अनन्तरं रोगनिवारणं शक्तिप्रयोग भविष्यति। रोगिभ्यः सूचयन्तु। रोगेभ्यः राहतं भविष्यति। यत् आगच्छति तत् किं लभ्यते। उमरगाम PDME केन्द्रे आगन्तु। ऑनलाइन RSVP गूगल p3ythf.com RSVP करिष्यति। तथा च मोबाइल नंबर +91 88 499 69887 इत्यत्र अपि सूचितं करिष्यति। RSVP अधिक सरलता हेतु हेल्पलाइन नंबर +91 799044 9894 संपर्कं करिष्यति। अहं P3Y पंचांगे लिखितान् सर्वान् उत्सवान् वर्गप्रेमेण आचरिष्यामि। विद्यार्थी P3Y कक्षा मई 4 मासिक शिवरात्रि एवं रोग निवारण P3Y कक्षा मई 25 अमावस्या अवरोध निवारण कक्षा मई 26 एषां वर्गे ग्रहदोष निवारणस्य अवरोध निवारणस्य च P3Y उतारविधिः भविष्यति। मई मासस्य प्रारब्ध परमजी भवद्भ्यः अर्पणं मम भाग्यं भद्रं कुरु। अस्य कारणात् अहम् एतत् मासिकं परं निवेदनं 2 वा अधिकेभ्यः जनाभ्यः प्रसारिष्यामि।
अहम अस्मिन् मासे उत्तमं कार्य करिष्यामि। P3Y कार्यकर्तॄणां सेवां करिष्यामि। तेषां प्रति सम्मानं करिष्यामि। सर्वेषां प्रति च उत्तमं व्यवहारं करिष्यामि। P3Y केन्द्रं स्वच्छं करिष्यामि। परमजीस्य आज्ञाम् अनुसरिष्यामि। वर्तमानसमये अपेक्षया मां सुखी, समृद्धं, शान्तं, स्वस्थम्, आनन्दितं, शक्तिशालीं, वीरं, विनयशीलं च कुरु। मम मई मासः P3Y शक्ति इत्यस्मात् श्रेष्ठः आसीत्। आवश्यकतानुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजितः मोबाइल नंबर +91 98 98 77 2036 संपर्कं करिष्यामि तथा अहं डॉक्टर अजित इत्यस्य आज्ञानुसारं भविष्यामि। पप्रवा 10 यथा एव इच्छा पूर्णा भवति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति अहं परमजी इत्यस्मै दास्यामि अथवा अहम् 1 लीटरं जलं वा 1 पुष्पं वा परमजी प्रदास्यामि। पप्रवा 11 यथा एव इच्छा पूर्णा भवति तथा अहं पकर्मध्ये गुड्लक् पप्रकार्ड 1 नूतनस्य व्यक्तिं प्रदास्यामि। अहम् एकम् ऑनलाइन P3Y वर्गे भागं गृह्णामि। P3Y वेबसाइट p3ythf.com अहं गमिष्यामि। अहं मम चमत्कारिकं P3Y अनुभवं वाट्सएप्तः 1-2 मिनिट् मध्ये प्रेषयिष्यामि। मम P3Y परमज्ञानं पत्रिका द्वितीयवर्षस्य 6th अंकः P3Y शक्ति से पुरुष विकास हिंदी गुजराती स्वगृहे प्राप्स्यति। एषां पत्रिकायाः वार्षिक सदस्यः भविष्यति इति मासिक परम निवेदनम् एवं तस्यं फलं परमजी भवद्भ्यः अर्पणम्।